श्री आदित्यहृदय स्तोत्रम् तथो युद्ध परिश्रान्तं समरे चिन्तया अस्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद्राम मगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वत्स समरे विजयस्यसे आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्य मक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको घोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो व्रपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्व्रह्यः प्रज्ञाः प्राणः ऋतुर्कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूखा गभस्तिमान् सुवर्णशद्रशो भानुर हिरण्यर्येता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन् सम्बुष्टत्व अष्टुवा मार्तण्डको अशुमान् हिरण्यगर्भः शिशिरस्पनो हस्करो रविः अग्निर्गर्भो अतीते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तोमो भेदी ऋग्यजुः सामरापरसगः धनवृष्टिरपां मित्रो विघ्नविधिर्प्लप्तवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्भ भवोद्भवः नक्षत्रग्रहताराणां मदीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन नमोस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्राक्षो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोस्तुते ब्रह्मोशानाच्युतेशाय सुरायादित्ववर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नगानाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे
नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तमेव सृजति प्रभुः पायत्तेष तपस्येष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् देवश्च कृतवस्त्वेव कर्तॄणां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुकः कशिश्चित्तानवि सीदति तो राघवः पूजस्वेन मेकाग्रो देवदेवं जगतमतिम् एतत्तिगुणितं जप्त्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवं मुक्त्वा ततो अगस्त्यो जगांस यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको अनभवत यदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्तवेदं परं हर्षमवात्पतवान् तीराचरणम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हर्तात्मा जयार्थ समुमागतप सर्वयत्नेन महता वर्तस्तस्य वधे भवत्।